कदाचित् गोपालान् विहितमख संभार विभवान् निरीक्ष्य त्वं शौर्ये मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छत् को वायं जनक भवदामुद्यम इति बभाषे नन्दस्त्वां सुतननु विधेयो मखवतो मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचं पितुरै भवानाः सरसं थिके तन्नो सत्यं मखवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षा किमिव बलिमिन्द्राय ददते इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाक्षितितले ततस्तेऽप्याराध्या इति जगदिध त्वं निजजनान् भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपा द्विजेन्द्रानर्चन्दो बलिमददुरुच्चैक्षितिभृते व्यधुप्रादक्षिण्यं सुभृशमनमन्नादरयुता त्वमादशैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवं तान् किमिह वितथं मे निगदितं गिरीन्द्रोऽस्नन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ता जहृषुरखिला गोकुलजुषः परिप्रीता याता खलु भवदुपेता व्रजजुषः व्रजं यावत्तावन्निजमखविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसा आक्रान्तहृदयः न सेहे देवेन्द्र त्वदुपरचितात्मोन्नतिरपि मनुष्यत्वं यातो मधुभिदपि देवेष्वविनयं विधत्ते चेन्नष्टस्त्रिदश सदसां कोऽपि महिमा ततश्च त्वं शिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिलमखवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् बिभ्राण कुलिशमयमभ्रे भगमनः प्रतस्थेन्यैरन्तर्दहनमरुदाद्यैर्विकसितो भवन्मायानैव त्रिभुवनपते मोहयतिकम् सुरेन्द्रक्रुद्धश्चेत् द्विजकरुणया शैलकृपयाप्यनातङ्गोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिभितिथि सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन्मम गदान् सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।